हरिः ॐ नमामि दूतं रामस्य सुखदं च सुरद्रमम् पीनदृत्तमहाबाहुं सर्वशत्रुनिवारणम् नानारत्नसमायुक्तकुण्डलादिविराजितम् सर्वदाभीष्टदातारं सतां वै Wow. वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन ना परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैत्वञ्च स्वशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतेन्द्रेण पूजितं च विधानतः त्रिवारं यः नित्यं स्तोत्रं भक्त्या द्विजोत्तमः म् लभते भीष्टं षण्मासाभ्यन्तरे खलु उत्पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इति श्रीव्यासराजविरचितम् यन्त्रोद्धारकहनुमत्स्तोत्रम् सम्पूर्णम्